ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ श्रां श्रीं श्रौं सः चन्द्रमसे नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ ब्रां ब्रीं ब्रौं सः बुधाय नमः। ॐ ग्रां ग्रीं ग्रौं सः गुरवे नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः। ॐ ह्रां ह्रीं ह्रौं सः